लक्ष्मीर धृतिश्छाया सिनीवाने गुहोस्तथा धनुश्च सुरसा चैव विनता कद्रुरेव च देवपत्न्यश्च याश्चोक्ता देवमातर एव च सर्वास्त्वामभिषिञ्चन्तु सुराश्चाप्सरसां गणाः नक्षत्राणि मुहूर्ताश्च पक्षाहोरात्रसन्धयः संवत्सरादिनेशाश्च क्षणाः काष्ठाः कलालवाः सर्वे त्वामभिषिञ्चन्तु कालस्यावयवाः शुभाः ये चान्ये मुनयो देवा देवव्रतपरायणाः सशिष्यास्त्वाभिषिञ्चन्तु सदाचारास्तपोधनाः सप्तर्षयः सदाराश्च ध्रुवस्थानानि यानि च मरेचिरत्रिः पुलः पुलस्त्यः क्रतुरङ्गिराः भृगुः सनत्कुमारश्च सनक् सरस्वती सुप्रेता वरदा भवतो सुमुहूर्तः सावधानाः सुलग्नाः सावधानाः दोर्भिर्युक्ता चतुर्भिः स्फटिकमणिः सदा इंद्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवं सिंहासरो सिंहासन आरोहण मुहूर्तः सुमुहूर्तोऽस्मिन् गृह्णन्तु सुमुहूर्तोऽस्तु याद्यग्निरधीरिमा आदेवेषु प्रयोदधत् अग्निर्हव्यान्यग्रमीत् दधद्रत्नानि दाशुषे तत्सुवर्णकुं हिरण्यमभवत् तत्सुवर्णस्य हिरण्यस्य जन्म य एव कुं सुवर्णस्य हिरण्यस्य जन्म वेद सुवर्ण आत्मना भवति हिरण्यपात्रं मधोः पूर्णं ददाति मधव्यो सानेते एकधा ब्रह्मण उपहरति एकधैव यजमानः आयुस्तेजो दधाति